ஒரு நிமிஷம், ஸ்டார்ட். ஸ்ரீ தேவி பாகவத்தில் வாசுபத விரத வர்ணனம் இந்த ஸ்லோகத்தை படிக்க போகிறேன். This is for Pashupata வர்ணனம் ஸ்லோகாஸ் ஃப்ரம் ஸ்ரீமத் தேவி பாகவதம். அத தசமோऽध्यायः. ஸ்ரீநாராயண உவாச்ச. ஆக்னேயம் கௌணமஜ்ஞானம் வம்சகம் ஞான சாதகம் கௌணம் நானாவிதம் வித்தி பிரம்ம பிரம்ம விதாம்பர அக்னிஹோத்ராக்னிஜம் தத்வ விரஜானலஜம் முனே ஔபாசன சமோத்பன்னம் சமீதக்னி சமுদ্भवம் பச்சனாக்னி சமுদ্भन्னம் தாவனல சமுদ্भवம் त्रैवर्णिकानां सर्वेषाम् अग्निहोत्र समुद्भवं विरजानलजं चैव दार्यं वस्य महामुने औपासन समुत्पन्नं गृहदानं विशेषतः समिदग्नि समुद्भन्नं दार्यं वै ब्रह्मचारिणा शूद्राणां श्रोत्रियागार वचनाग्नि समुद्भवम् अन्येषामपि सर्वेषां साधार्यं दावनलो भवद् कालचित्रं पौर्णमासी देशस्वीयपरिग्रहः क्षेत्ररामाध्यरण्यं वा प्रशस्तशूललक्षण सुशुभलक्षणः तत्र पूर्वत्रयोदश्यां सुस्नादसुहृदात्मिकः अनुज्ञाप्य स्वमाचार्य सम्भूज प्रणेपत्य च भूजा वैशेषिकीं कृत्वा शुक्लां वरदरस्वयं शुद्धयज्ञो भवदीति स शुक्लमाल्यानुलेपनः दर्भासने समासीनो दर्भपुष्टिं गृह्य च प्राणायामन्त्रयं कृत्वा ब्राङ्मुखो वाग्युधन्मुखः ध्यात्वा देवं च देवीं च तद्विज्ञापनवर्त्मना व्रतमेधत् करोमीति पदे सङ्कल्पदीक्षितः यावच्छरीरपादं वा द्वादशाब्धमधावि वा तदर्थं वा मासद्वासकं तु वा तदर्थं वा मासमेकमदावि वा दिनद्वादशकं वापि दिनषट्कमधावि वा तदर्थं दिनमेकं वा वृतसङ्कल्पनावधि अग्निमादाय विधिवत् विरजा होमकारणात् उद्वाज्येन समिद्भिश्च सरुणा च यथाविधि उदाहाद्पुरतो भूयत् तत्त्वानां शुद्धिमुद्दिशन् जुहुयां मूलमन्त्रेण धैर्येण समिधादिभिः तत्त्वा एतानि मे देहे सुद्यन्दामित्यनुस्मरन् पश्चादूधादि तन्मात्रा पञ्चकर्मेन्द्रियाणि च ज्ञानकर्मविभेदेन पञ्च पञ्च विभागशः योगादिधातव शब्द पञ्च प्राणादिवायवः मनोबुद्धिरहङ्कारो गुणा प्रकृतिपूरुषौ रागो विद्या कला चैव विदति काल एव च माया च शुद्धविद्या च महेश्वर सदाशिवो शक्तिश्च शिवदत्वं च तत्त्वानि क्रमशो विदुः मन्त्रैषु विरजैर्हुत्वा ओदाशो विरजो भवेत् अध होमयमादाय पिण्डीकृद्ध्याभि मन्त्रय च त्रयं न्यस्याग्नौ तं च संरक्ष्य दिने तस्मिन् हरिष्ययो प्रभाते च चतुर्दश्यां कृत्वा सर्वं पुरोदितं तस्मिन् दिने निराहार कालशेषं समापये प्रातः पर्वणे चाभ्येवं कृत्वा होमा वावसानतः उपसंहृत्य रुद्राग्निं गृहीत्वा भस्म यत्नतः ततश्च चडिलो पुण्ड। शकोशिकैकजड एव च भूत्वा स्नात्वा पुनर्वीत लज्जसेत्यादिगम्बरः अन्यकाषाय वसनस् शर्म श्रीराम्बरोदव एकाम्बरो वल्कं लवान् भवेदन्ती च मेघलीये प्रक्षाल्य शरणोपच द्विराजं व्यात्मनस्तदुं सङ्कलीकृत्य दद्वस्य विरजानलसम्भवम् अग्निरुद्ध्यादिभिर्मन्त्रै सद्भिरार्धवनैक्रमाद् विभृज्याङ्गानि मूर्धादि चरणान्तं शतैः स्पृशेत् ततस्तेन क्रमेणैव समोदूल्य च भस्मदा भस्मना सर्वाङ्गो दूतलं दूलनं कुर्या प्रणवेन शिवेन वा ततश्च पुण्ड्रं रचयेत् त्र्यायुष समाह्वयं विभर्म शिवभावं समागम्य शिवभावमदाचरे कुर्यास्त्रीसन्त्यमभ्येव मेधपाशुपदं वृथं भुक्तिमुक्तिप्रदं चैव पशुत्वं विनिवर्धये तत्पशुत्वं परित्यज्य कृत्वा पाशुपदं वृतं पूजनीयो महादेवो लिङ्गमूर्ति सदाशिवः भस्मस्नानं महापुण्यं सर्वसौख्यकरं परम् आयुष्यं बलमारोग्यं श्रीपुष्टिवर्धनं यतः रक्षात मङ्गलार्थं च सर्वसम्पत् समृद्धये।